अथ 65तमः सर्गः। तप्यमानम् तदा रामम् सीताहरणकर्षितम् लोकानामभवेयुक्तम् साम्वर्तकमिवानलम् वीक्षमाणम् धनुः सज्यम् निःश्वसन्तम् पुनः पुनः दग्धुकामम् जगत्सर्वम् युगान्ते च यथाहरम् अदृष्टपूर्वम् सङ्क्रुद्धम् दृष्ट्वा रामम् स लक्ष्मणः अब्रवीत् प्राञ्जलिर्वाक्यम् मुखेन परिशुष्यत पुरा भूत्वा मृदुर्दान्तः सर्वभूतहिते रतः न क्रोधवशमापन्नः प्रकृतिम् हातुमर्हसि चन्द्रे लक्ष्मीः प्रभासूर्ये गतिर्वायौ भुवि क्षमा एतच्च नियतम् नित्यम् त्वयि चानुत्तमम् यशः एकस्य नापराधेन लोकान् हन्तुम् त्वमर्हसि ननु जानामि कस्यायम् भग्नः साङ्ग्रामिको रथः केन वा कस्य वा हेतोः स युगः स परिच्छदः खुरनेमिक्षतश्चायम् सिक्तो रुधिरबिन्दुभिः देशो निर्वृत्तसङ्ग्रामः सुघोरः पार्थिवात्मजा एकस्य तु विमर्दोऽयम् न द्वयोर्वदताम् वरा न हि वृत्तम् हि पश्यामि बलस्य महतः पदम् नैकस्य तु कृते लोकान् विनाशयितुमर्हसि युक्तदण्डा हि मृदवः प्रशान्ता वसुधाधिपाः सदा त्वम् सर्वभूतानाम् शरण्यः परमागतिः को नु दारप्रणाशम् ते साधु मन्येत राघव सरितः सागराः शैलादेव गन्धर्वदानवाः नालम् ते विप्रियम् कर्तुम् दीक्षितस्येव साधवः येन राजन् हृता सीता तमन्वेषितुमर्हसि मद्वितीयो धनुष्पाणिः सहायैः परमर्षिभिः समुद्रम् वा विचेष्यामः पर्वतांश्च वनानि च गुहाश्च विविधा घोराः पद्मिन्यो विविधास्तथा देवगन्धर्वलोकांश्च विचेष्यामः समाहिताः यावन्नाधिगमिष्यामस्तव भार्यापहारिणम् न चेत्साम्ना प्रदास्यन्ति पत्नीम् ते त्रिदशेश्वराः कोसलेन्द्र ततः पश्चात् प्राप्तकालम् करिष्यसि शीलेन साम्ना विनयेन सीतान्नयेन न प्राप्स्यसि चेन्नरेन्द्र ततः समुत्सादय हेमपुङ्खैर्महेन्द्रवज्रप्रतिमैः शरौघैः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 65तमः सर्गः।